श्रीमद्भ्यः रंगनाथ शर्मा महोदयेभ्यः सादरं नमो नमः। इदानीं कतिचन प्रश्नाः श्रीमत् प्रति पृच्छते मया। श्रीमतां बाल्ये संस्कृताध्ययनं प्रति कथं प्रेरणा लब्धा? प्रथमम् अस्य प्रश्नस्य उत्तरं दीयते। मया संस्कृतभाषा व्यसनीया इति इच्छा पूर्वं नाभूत्। लोयर् सेकेण्डरी इति एग्जामिनेशन् तत्र आसीत्, तावत्पर्यन्तमेव मया प्रथमम् अध्ययनं कृतम्। यदा लोयर् सेकेण्डरी परीक्षायाम् अहम् उत्तीर्णो अभवम् तदा हैस्कूल् प्रौढशाला तां प्रविश्य तत्र आङ्ग्लभाषा अभ्यसनीया इत्येवं मम इच्छा अभवत्। परन्तु मम ग्रामस्य समीपे प्रौढशाला नाभवत्, अन्यत्र गन्तुं कथम् अहं शक्नुयां? तत्र यदि गच्छामि तर्हि भोजनादिव्यवस्था कथं? तत्र धनं दातुं मम पित्रोः शक्तिः नासीत्, तस्मात् कारणात् अहं प्रथमम् अध्ययनं कुर्याम् इति इच्छायाः कथं परिहारः इति विचारितवान्। तदा अगडि आनन्दवने काचन पाठशाला अस्ति, तत्र संस्कृतभाषा अध्याप्यते, भोजनादिव्यवस्थापि तत्र भवति, तत्र किमपि शुल्कं न देयम् इति ज्ञातम्। तस्मात् कारणात् अहं हावेरी समीपस्थे अगडि आनन्दवने अभ्यासं कर्तुं तत्र अगच्छम्। तत्र तावत् संस्कृतभाषायाः अध्ययनाय उपाध्यायाः अभवन्, परन्तु भोजनादिव्यवस्था सम्यक् नासीत्। तथापि तत्रैव अहम् अध्ययनं करोमि इति इच्छया अवधम्, मासत्रयमेव। तावता महान् ज्वरः माम् आक्रम्य पीडितवान्। तेन ज्वरेण बाधितोऽहं, तत्र कथम् अध्ययनं करोमि इति चिन्तया नतमस्तक आसम्। तत्र भोजनाद्यभावेन समीचीनभोजनाद्यभावेन ते ज्वरादिकं भवति, तस्मात् कारणात् इतः त्वं गृहं गच्छ इति बहवः माम् अभ्यथाय। तत्र अध्ययनं कर्तुम् अशक्तोऽहं, पुनः गृहमागतवान्। एवं स्थिते धनादिकं नास्ति, अध्ययनं कुर्यां कथमिदम् इति विचारयन् आसम्। तदा मद्गृहसमीपे केळदि इति ग्रामः वर्तते, तत्र संस्कृतम् अध्याप्यते इति ज्ञात्वा तत्र गन्तुं शक्तो अहं, परन्तु
तत्र भोजनादि व्यवस्था कथम इति विचारयन् दुःखेन आसम्। तदा मम पिता करुणया केळदी ग्रामं गत्वा तत्र भोजनादि व्यवस्थायाः आनुकूल्यं कल्पितवान्। कथम इति चेत् तत्र केशवशास्त्रिणः इति अध्यापकः अभवन्। ते एकस्मिन् गृहे भोजनादिकं कर्तुं शक्यते, तत्र भवतु सः बालकः केवलं किमपि वार्षिकं मूल्यं यदि दास्यसि तर्हि तत्र भोजनादिव्यवस्था भवति इति केशवशास्त्रिणः उक्तवन्तः। तत् श्रुत्वा मम पिता गृहमागम्य यदि त्वं तत्र गच्छसि अत्र अन्यं व्यवस्थामहं करिष्यामि इति उक्तवान्। ततः अहं केळदीग्रामं गत्वा संस्कृतम् अभ्यसितुम् आरब्धवान्। एवञ्च इच्छया इदं प्राप्तं न अपि तु अनिच्छयैव मार्गान्तरस्य अभावात् कथमपि विद्याध्ययनं कर्तुम् इच्छामि, भवतु संस्कृतमपि अध्येष इत्येवं भावेन संस्कृताध्ययनम् आरब्धवान्। ततश्च तत्रैव मम आसक्तिः दृढा अभवत् अध्ययनकाले। एवञ्च तत्र पाठशालायां काव्यपरीक्षां दातुम् इच्छया काव्यपरीक्षायाम् अहम् उपाविशं। तत् काव्यपरीक्षा अभवत्, ततः अध्ययनेच्छया अहं बेङ्गलूरुनगरम् आगतवान्। अत्र संस्कृतमहापाठशालां प्रविश्य स्वेच्छयैव अध्ययनं कर्तुम् आरब्धवान्। महान् तु विघ्नः अभवन्, परन्तु अहं हठेन आरब्धवान्। क्रमेण आङ्ग्लभाषापेक्षया संस्कृताध्ययनमेव वरम् इति भावना मयि उदभूत्। इदं तु संस्कृतजगतः अहोभाग्यमेव इति मन्ये। संस्कृतं संस्कृतजगतः यद् श्रीमतां संस्कृतं प्रति अभिरुचिः उदभूत्, श्रीमन्तः संस्कृतमेव अध्ययनं कर्तुं प्रारब्धवन्तः, इदं संस्कृतजगतः अहोभाग्यमिति अहं मन्ये। यतः संस्कृतजगत् उपकृतः श्रीमद्भिः। अस्तु, एवं यथा यथा अहं संस्कृताध्ययनं कर्तुम् इच्छया आरब्धवान्, ततस्ततः संस्कृते एव मम इच्छा अवर्धत। तत्र विद्यमाना काचित् संस्कृतिः अस्ति अस्मदीया भारतीया इति ज्ञात्वा संस्कृतम् आङ्ग्लभाषयापि भाषायाः अपि उत्तमतरा इति भावनया संस्कृताध्ययनम् अभ्युपगम्य तत्रैव अहम् आरम्भ तदानीम् इदानीमपि संस्कृताध्ययनं यत् कृतम् अनिच्छयापि तत् भगवतः उपकार एव, भगवदिच्छयैव अहं संस्कृतम् अध्ययनं कर्तुं संस्कृताध्ययनं कर्तुम् आरब्धवान्। तत् तादृशः अवकाशः मया लब्धः इति भगवन्तमेव नमामि, संस्कृताध्ययनमेव उत्तमम् इति भावना मयि अत्र इदानीमपि दृढा अस्ति। तदा
श्री श्रीमता अध्यापका के आसन सहपाठिनश्च के आसन इति ज्ञातुम् इच्छामि। अत्र संस्कृत महापाठशालायां व्याकरणशास्त्रम् अध्येतुम् अहम् आरब्धवान्। किं कारणमिति चेत् केळदिग्रामे श्रीमन्तो नारायणशास्त्रिणः मम व्याकरणाध्ययनम् आरब्धवन्तः। तेषाम् अध्ययनप्रकारस्तादृशो अभूत् यः मम व्याकरणशास्त्रे प्रीतिः अधिका अभूत्। तस्मात् कारणात् अत्र व्याकरणशास्त्रं साहित्यशास्त्रं न्यायशास्त्रं चेति त्रिविधं शास्त्रम् अध्याप्यते स्म तस्मिन् काले। अत्र वेदान्ताध्ययनं नाभूत्। एवं स्थिते अहं व्याकरणशास्त्रमेव अवचित्य तच्छास्त्रम् आरब्धुम् अवकाशं लब्ध्वा तत्रैव अहम् अरमे। श्रीमतां कन्नडभाषायां बहवो ग्रन्था अनूदिता संस्कृतात्। कन्नडभाषां प्रति कथं वा अभिरुचिः? अभिरुचिः इति चेत् कन्नडभाषा खलु अस्मदीया मातृभाषा। उद्योगलाभार्थं कन्नडविद्वत्परीक्षायाम् अहम् उपविश्य उत्तीर्णो अभवं। मैसूरुनगरे कन्नडपण्डितपरीक्षा इति परीक्षा अभूत्। तां परीक्षाम् अहं उपविश्य उत्तीर्णवान्। मद्रास् यूनिवर्सिटि इत्यत्र विश्वविद्यालये तदा कन्नडविद्वान् इति परीक्षा अभूत्। तत्रापि अहम् उपविश्य कन्नडविद्वत्परीक्षायाम् उत्तीर्णो अभवं, तत्तु उद्योगार्थम्। एवञ्च कन्नडभाषाध्ययनमपि सम्पूर्णमभूत्। संस्कृतभाषायामपि व्याकरणशास्त्रम् अधीत्य तत्र उत्तीर्णो अभवं। तदनन्तरम् अलङ्कारशास्त्रम् इति यदुच्यते तत्रापि विद्वत्परीक्षायाम् उपविश्य उत्तीर्णो अभवम्। अस्मदीया जनाः संस्कृते यद्यत् वर्तते तत् अभ्यस्य तत्र प्रीतिं लभताम् इत्यभिप्रेत्य कानिचित् पुस्तकानि अहं कन्नडभाषायां रचितवान्। यतः कन्नडभाषा स्वीकृता कन्नड इति चेत् कन्नडभाषा अस्मदीया मातृभाषा। जनाः सर्वे कन्नडभाषायां वदन्ति। अत्र सर्वैः संस्कृतभाषा अध्येतुं न शक्यते। तस्मात् कारणात् यत् मुख्यं मुख्यं वस्तु संस्कृतभाषायाम् अस्ति तत् जानन्तु अस्मदीयाः कन्नडभाषा कन्नडभाषिणः इत्यभिप्रायेण कन्नडभाषायामपि कानिचित् पुस्तकानि विरचय। अग्रे का वृत्तिः अवलम्बिता श्रीमद्भिः? का वृत्तिः अवलम्बिता श्रीमद्भिः? का वृत्तिः? वृत्तिः अध्यापकवृत्तिः संस्कृतभाषाध्ययने कृते का वृत्तिः अन्या लभ्यते? नास्ति अन्या वृत्तिः अध्यापकवृत्तिं विना। एव अध्यापकवृत्तिः कदा आरब्धा? कस्मिन् वर्षे इति? कदा आरब्धा? यदा उत्तीर्णो भवं संस्कृतभाषायां विद्वत्परीक्षायां ततः का वृत्तिराश्रयणीया कुत्राश्रयणीया इति विचारयन् आसं। तत्र काचित् वृत्तिः बेलूरु पट्टने लब्धा, सा अध्यापकवृत्तिः। तत्र प्राविशं, ततः परं द्वौ वा अथवा त्रयो वा
संवत्सर संवत्सर तत्र अध्यापकवृत्ति आसन ततः परं वर्ग इत्युच्यते ट्रान्स्फर् इति ज्ञान इति मार्गेण बेङ्गळूरुनगरे विद्यमानायां संस्कृतमहापाठशालायां यत्राहं विद्यार्थी अभवं तत्रैव अहम् अध्यापको अभवं व्याकरणशास्त्रे अपि तदानीं विद्यार्थिनः विद्यार्थिनां संख्या सम्यक् आसीत् वा विद्यार्थिनां संख्या यथा अन्येषु शास्त्रेषु तथा अत्रापि द्वौ वा त्रयो वा विद्यार्थिनः द्वित्राः अवर्तन्त परन्तु व्याकरणशास्त्राध्ययने आसक्तिमन्तः केचित् विद्यार्थिनः तदा अभवन् अद्यापि सन्ति एवमेव अन्यत्रापि न्यायशास्त्रेपि द्वौ वा त्रयो वा तत्र भवन्ति आसक्ति वेदान्तशास्त्रेपि तथा अलङ्कारशास्त्रेपि तथा यतः जीवनार्थं मनुष्यः प्रवर्तते जीवनार्थं काचित् वृत्तिराश्रयणीया यदि संस्कृतभाषा एव भाषा अधीयते तर्हि का वृत्तिराश्रयणीया अध्यापकवृत्तिं विना अध्यापकवृत्तिश्च परिमिता भवति न तु अति वृत्तयः बहवः न सन्ति खलु संस्कृताध्ययने कृते तस्मात् स्वाभाविकेन जनानां तत्र प्रवृत्तिः न भवति केचिदेव यथा मया मार्गान्तरस्य अभावात् संस्कृतभाषा आश्रिता तथा मार्गान्तरस्य अभावेनैव जनाः संस्कृतभाषायां प्रवर्तन्ते यदा प्रवर्तन्ते तदा तत्र प्रीतिः वर्धते एव अस्मिन् विषये नास्ति संशयः संस्कृताध्ययने काचित् नवीना पद्धतिः क्रमः आनेतव्या इति बहवः अभिप्रयन्ति यतः केवलं प्राचीनसंस्कृताध्ययनक्रमेण वृत्तिर्न लभ्यते आधुनिकविद्या तत्र न निवेशिता अतः नवीनया पद्धत्या अध्ययनम् आवश्यकम् इति बहूनाम् अभिप्रायः अस्ति एषः अभिप्रायः परन्तु यदि कालेज् इत्यत्र प्रविश्यते तदा संस्कृतभाषायाः स्थितिः केवलम् अल्पी अस्ति तत्र अन्याः विषयाः अन्ये विषयाः खलु तत्र अध्याप्यन्ते अवकाशो नास्ति संस्कृताध्ययनस्य तत्र केवलं द्वितीया भाषा इति स्थाने तत्र किञ्चित् अध्याप्यते तदध्ययनम् अत्यल्पं तस्मात् कारणात् संस्कृताध्ययनं महापाठ कालेज् इत्यादौ इङ्ग्लिष् भाषा यत्र अध्याप्यते तत्र ज्ञानं केवलम् अल्पीयः भवति शास्त्रेषु पाण्डित्यं गन्तुं तत्र न शक्यते कालेज् इत्यत्र तस्मात् संस्कृतमहापाठशाला एव प्रवेष्टव्या यदि ज्ञानं ज्ञानाधिक्यम् अपेक्ष्यते व्याकरणशास्त्रमस्ति तर्कशास्त्रमस्ति वेदान्तशास्त्रमस्ति एतत् शास्त्रं कथम् अध्याप्यते काले आङ्ग्लपाठशालासु नैव शक्यते अध्ययनं केवलं भाषायाः परिचयो भवति काले इत्यत्र न तु शास्त्रे पाण्डित्यं तस्मात् कारणात् यदि सर्व यदि शास्त्रज्ञानम् आवश्यकं ज्ञानस्य आधिक्यम् अपेक्ष्यते तर्हि पाठशालायामेव न तु कालेज् इत्यत्र तथा च प्राचीनपद्धत्यैव अध्ययनं वरं शास्त्ररक्षणार्थमिति श्रीमताम् अभिप्रायः सत्यं प्राचीनपद्धतैव पद्धतिरेव गरीयति एवं
इदानीं संस्कृत विश्वविद्यालयः प्रचलति तत्र तु प्राचीन पद्धत्या न पाठ्यते कुतो न पाठ्यते तत्र विषय संस्कृत कॉलेज वर्तते पूर्वमेव आङ्ग्लभाषा इत्यादि विषयाणाम् आधिक्यात् तत्र प्राचीनपद्धत्या शिक्षयितुं शक्यते वा इदानीं संस्कृतविश्वविद्यालयः यत्र वर्तते तत्र संस्कृतमहा शास्त्राध्ययनमेव श्रेष्ठस्थानं प्राप्तम् यदि तत्रापि श्रेष्ठस्थानं न लभ्यते आङ्ग्लभाषादिकारणम् आङ्ग्लभाषादि प्रदेशात् तदा संस्कृतविद्यालये इत्येव तत्र वक्तुं न शक्यते अन्ये यथा विश्वविद्यालयाः सन्ति तादृशः एव अत्रापि प्रचलति अयं विश्वविद्यालयो भवति तथा च संस्कृतप्रसाराय प्रगत अध्ययनाय च विश्वविद्यालयः आवश्यकः एव विश्वविद्यालयः आवश्यकः संस्कृताध्ययनं तत्र कर्तव्यं तत्र शास्त्राणामेव प्रामुख्यम् अन्येषां विषयाणां तु किञ्चित् किञ्चित् एव प्रवेशः भवति इदानीं संस्कृत अन्यथा मार्गान्तरं नास्त्येव इदानीं संस्कृतभारती जगति सर्वत्र संस्कृतप्रसाराय प्रयतते इदमपि वरमिति मन्ये सन्ति सत्यं महान् महत् कार्यं कृतं संस्कृतभारत्या बहवः स्वयंसेवकाः यदा अक्षरमिति संस्था वर्तते खलु समीपे एवम् एवं तादृशाः कार्यकर्तारः आवश्यकाः संस्कृतप्रेरण प्रचारार्थं संस्कृतप्रचारः कुतः आङ्ग्लभाषा न प्रचार्यते इत्यादि प्रश्नाः सम्भवन्ति संस्कृतभाषा इदानीं यथास्थानं आवश्यकं स्थानं न लभते इति कृत्वा संस्कृतप्रचाराय काचित् संस्था अभूत् एवं विश्वविद्यालयेषु अपि संस्कृतस्यैव प्राधान्यम् आवश्यकम् एव अन्यासां भाषाणां प्रवेशः अल्पीय यदि भवति तर्हि भवतु श्रीमतां बहवः ग्रन्थाः प्रकाशिताः तत्र बहवः ग्रन्थाः प्रकाशिताः तत्र केषाञ्चन प्राधान्येन केषाञ्चन ग्रन्थानां नामानि उल्लिखन्तु तत्र संस्कृतभाषायाम् आधिक्यं नास्ति मम ग्रन्थरचना एवं ग्रन्थरचनायाः आधिक्यं नास्ति कुतः इति चेत् तत्र संस्कृतभाषायां विविधाः ग्रन्थाः सन्त्येव तत्प्रचाराय तादृशः ग्रन्थः एव अलं किन्तु कन्नडभाषायां ग्रन्थाः आवश्यकाः संस्कृते यद्यद् वर्तते तत् अन्येषामपि वस्तु भवतु तेषामपि तत्र ज्ञानम् आवश्यकं यतः अस्मद्देशे संस्कृतेनैव प्राचीनाः ऋषयः ग्रन्थान् अरचयन् तत्रत्याविषयः येषामपि वस्तु स्वाधीनं किञ्चित् भवति इत्येवं मम प्रवृत्तिः तस्मात् कारणात् कानिचित् पुस्तकानि कन्नडे मया लिखितानि संस्कृतभाषायामपि इदानीं प्रौढशाला वर्तते खलु प्रौढशालायां संस्कृतविद्यार्थिनः केचन भवन्ति ते तु तत्र संस्कृतनाटकम् अभिनेतुमिच्छन्ति परन्तु दीर्घकालः तत्र न दीयते तेषां नाटकप्रदर्शनाय केवलम् एका घण्टा आवश्यका भवेत् तदर्थं पुस्तकद्वयं मया लिखितम् एकम् एकचक्रम् इति नामधेयम् अन्यत्
बाहुबलिविजयः नाटकं नाटकं एकया घण्टया पूरयितुं समर् शक्यते तदा अभिनयः एव ततश्च इति अवधपुस्तक लघुकाव्यान्यपि रचितानि श्रीमद्भिः काव्योद्यानम् काव्योद्यानमिति मया लिखितानि यानि यानि पद्यानि कवितारूपाणि सन्ति तानि सङ्गृह्य एकं पुस्तकं मया प्रकाशितं कदाचित् राष्ट्रभाषाभिमानेन रचिता संस्कृतकविता हिन्दीभाषायाम् अनूदिता इति श्रुतं मया न जाने अहम् एवं कानि केचित् प्रबन्धाः मया लिखिता यथा संस्कृतं नाम संस्कृतभाषा सर्वासां भाषाणां मातृस्थानं लभते इत्यभिप्रायेण केचित् प्रबन्धाः पत्रिकासु प्रकटिताः यदा सम्भाषणसन्देशः वर्तते तदा व्याकरणशास्त्रमधिकृत्यापि रचिताः अनेका प्रबन्धाः तत्र पदविवेकः इत्यत्र प्रकाशिताः दृष्टा मया पदविवेकः इत्यत्र ग्रन्थे श्रीमतां व्याकरणशास्त्रमधिकृत्य रचिताः सन्ति पूर्वं बहवः प्रबन्धाः तत्र तत्र लिखिताः काश्याम् एका संस्कृतपत्रिका अस्ति मैसूरुनगरे सुधर्मा इति प्रचलति आसीत् तत्र बहूनि लेखनानि प्रकटितानि अभवन् कन्नडभाषायां स्वतन्त्रतया अपि ग्रन्थाः रचिताः अपि केचित् प्रबन्धाः विरचिताः यत्र संस्कृतभाषायाः प्रामुख्यम् आधिक्यञ्च प्रतिपादितम् एवं तत्र प्राधान्येन कन्नडभाषायाः ग्रन्थाः मनुस्मृतिमधिकृत्य कन्नडभाषायां ग्रन्थो रचितः एको रचितः तत्र स्त्रीणां स्वातन्त्र्यं नास्ति स्त्रियः अस्वतन्त्राः कार्याः इत्येवं मनुना केचन आधुनिकाः लेखनानि लिखन्ति मनुः पक्षपाति स्त्रियः नारीः दूषयति पुरुषान् प्रशंसन्ति इत्येवं रीत्या अस्वतन्त्रा स्त्रियः कार्याः इति मनोः उद्घोषः इत्यभिप्रायः स्त्रीस्वातन्त्र्यं तैः मानवशास्त्रं नाम मनुः नैव दृष्टा न स्पृष्टा केवलं न स्त्री स्वातन्त्र्यमर्हति इत्येकं वाक्यं विरुक्त्वा मनुं दूषयन्ति मनुस्मृतिः मया अधीत तत् भवान् दूषयेत् एषः जनाः मनोः स्वभावं गुणं किमपि अज्ञात्वा एवं लिखन्ति इति निश्चयो अभूत् मया तस्मात् कारणात् मानवधर्मशास्त्रम् इत्येकं पुस्तकं कन्नडभाषया अधिकं तत्र मनोः स्त्रीषु महद्गौरवम् अस्ति यत्र नार्यः पूज्यन्ते तत्रैव गृहे सम्पदभिवर्धते इत्येवं रीत्या बहु बहवः सन्दर्भाः प्रतिपादितः मानव